గోవింద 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 अन्यतो वैश्वानर इत्यन्यतः वैश्वानरः सुवर्गाय लोकाय सुवर्गायेति सुमहागाय लोकाय प्राभवत् अभवदूर्ध्वः ऊर्ध्वः हवै वा एषः एष आततः आतत आसीत् आतत इत्याततः आसीत् ते देवाः देवा एतं वैश्वानरं पर्यौहन् औहन् सुवर्गस्य लोकस्य सुवर्गस्येति सुमहार्गस्य लोकस्य प्रभूत्या ऋतवः प्रभूत्या इति प्रभूत्यै ऋतवो वै वा एतेन प्रजापतिमयाजयन् प्रजापतिमिति प्रजापतिम् अयाजयन्तेषु तेष्वार्धोत् आर्धोदधि तदृद्धोति ऋद्धोतिह हवै वा ऋत्विक्षु यः य एवं विद्वान् द्वादशाहेन यजते द्वादशाहेनेति द्वादश अहेन यजते अस्मिन् ऐच्छन्त सः रसमः वसन्ताय प्रायच्छत् अयच्छत्यवम् यवम् वर्षाभ्यो व्रीहीन् शरदे माशतिलौ हेमन्तशिशिराभ्याम् माशतिलाविति माशतिलौ हेमन्तशिशिराभ्याम् तेन हेमन्तशिशिराभ्यामिति हेमन्तशिशिराभ्याम् तेनेन्द्रम् प्रजापतिरयाजयत् प्रजापतिरिति प्रजापतिः अयाजयत्ततः ततो वै वा इन्द्रः आहुरानुजावरस्य यज्ञः आनुजावरस्येत्यानुजावरस्य यज्ञ इति सः स हि ह्येतेनाग्रे यजत अयजतैषः एषः वै कुणपमत्तियः यः सत्रे प्रतिगृह्णाति पुरुषगुणपम् प्रतिगृह्णाति पुरुषगुणपमश्वगुणपम्
पुरुषगुणपमिति पुरुषगुणपम् अश्वगुणपं गौः अश्वगुणपमित्यश्वगुणपम् गौर्वै वा अन्नम् अन्नय्येन येन पात्रेण पात्रेणान्नम् अन्नं बिभ्रति बिभ्रति यत् यत्तत् तन्न न निर्णे निजति निर्णे निजति ततः निर्णे निजतीति निः निजति ततोधि अधिमलम् मलं जायते जायत एकः एक एव यजेत यजेतैकः एको हि प्रजापतिः प्रजापतिरार्ध्नोत् प्रजापतिरिति प्रजापतिः आर्धो द्वादश द्वादश रात्रिः रात्रिर्दीक्षितः दीक्षितः स्यात् स्याद्वादश द्वादश मासाः मासाः संवत्सरः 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 संवत्सर इति संवत्सरः संवत्सरः प्रजापतिः संवत्सर इति संवत्सरः प्रजापतिः प्रजापतिः प्रजापतिरिति प्रजापतिः प्रजापतिर्वाव प्रजापतिरिति प्रजापतिः वावैषः एष एषः एषः हतु त्वयि वै जायते जायते यः यस्तपसः तपसोऽधि अधिजायते जायते चतुर्धा चतुर्धा वै चतुर्धेति चतुर्धा वा एताः एतास्तिस्रस्तिस्रः तिस्रस्तिस्रो रात्रयः तिस्रस्तिस्र इति तिस्रः तिस्रः रात्रयो यत् यद्वादश द्वादशोपसदः उपसदो याः उपसद इत्युपसदः याः प्रथमाः प्रथमा यज्ञम् यज्ञम् ताभिः ताभिः संभरति भरति याः या द्वितीयाः द्वितीया यज्ञम् यज्ञम् ताभिः ताभिरा आरभते रभते याः यास्तृतीयाः तृतीयाः पात्राणि पात्राणि ताभिः ताभिर्निः निर्णे निक्ते निक्ते याः याश्चतुर्थीः चतुर्थीरपि अपि ताभिः ताभिरात्मानम् आत्मानमन्तरतः अन्तरतः शुन्धते शुन्धते यः यो वै वा अस्य अस्य पशुम् पशुमत्ति अत्तिमागुंसम् मागुंसगुंसः सोऽत्ति अत्ति यः यः पुरोडाशम् पुरोडाशम् मस्तिष्कम् मस्तिष्कगुंसः स यः यः परिवापम् परिवापम् पुरीशम् परिवापमिति परिवापम् पुरीशगुंसः स यः य आज्यम् आज्यम् मज्जानम् मज्जानगुंसः स यः यः सोमम् सोमम् यस्वेदम् स्वेदगुंसः सोऽपि अपि ह वै वा अस्य अस्य शीर्षण्याः शीर्षण्या निष्पदः निष्पदः प्रति निष्पद इति निःपदः प्रतिगृह्णाति गृह्णाति यः यो द्वादशाहे द्वादशाहे प्रतिगृह्णाति द्वादशाह इति द्वादश अहे प्रतिगृह्णाति तस्मात् प्रतिगृह्णातीति प्रतिगृह्णाति तस्मात् द्वादशाहेन द्वादशाहेन न द्वादशाहेनेति द्वादश अहेन न याज्यम् याज्यम् पाप्मनः
पाप्मनो व्यावृत्यै व्यावृत्या इति वि आवृत्यै एकस्मै स्वाहा स्वाहा द्वाभ्यां स्वाहा स्वाहा त्रिभ्यः त्रिभ्यः स्वाहा त्रिभ्यः त्रिभ्यः स्वाहा चतुर्भ्यः चतुर्भ्यः स्वाहा चतुर्भ्यः चतुर्भ्यः स्वाहा पंचभ्यः पंचभ्यः स्वाहा पंचभ्यः पंचभ्यः स्वाहा षड्भ्यः षड्भ्यः स्वाहा षड्भ्यः षड्भ्यः स्वाहा सप्तभ्यः सप्तभ्यः स्वाहा सप्तभ्यः सप्तभ्यः स्वाहा अष्टाभ्यः अष्टाभ्यः स्वाहा स्वाहा नवभ्यः नवभ्यः स्वाहा नवभ्यः नवभ्यः स्वाहा दशभ्यः दशभ्यः स्वाहा दशभ्यः दशभ्यः स्वाहैकादशभ्यः एकादशभ्यः स्वाहा एकादशभ्यः स्वाहा द्वादशभ्यः द्वादशभ्यः स्वाहा द्वादशभ्यः द्वादशभ्यः स्वाहा त्रयोदशभ्यः त्रयोदशभ्यः स्वाहा त्रयोदशभ्यः त्रयोदशभ्यः स्वाहा चतुर्दशभ्यः चतुर्दशभ्यः स्वाहा चतुर्दशभ्यः चतुर्दशभ्यः स्वाहा पंचदशभ्यः पंचदशभ्यः स्वाहा पंचदशभ्यः पंचदशभ्यः स्वाहा षोडशभ्यः षोडशभ्यः स्वाहा षोडशभ्यः षोडशभ्यः स्वाहा सप्तदशभ्यः सप्तदशभ्यः स्वाहा सप्तदशभ्यः सप्तदशभ्यः स्वाहा अष्टादशभ्यः अष्टादशभ्यः स्वाहा अष्टादशभ्यः अष्टादशभ्यः स्वाहैकात् एकान्न न विगुंशत्यै विगुंशत्यै स्वाहा स्वाहा नवविगुंशत्यै नवविगुंशत्यै स्वाहा नवविगुंशत्या इति नवविगुंशत्यै स्वाहैकात् एकान्न न चत्वारिगुंशते चत्वारिगुंशते स्वाहा स्वाहा नवचत्वारिगुंशते नवचत्वारिगुंशते स्वाहा नवचत्वारिगुंशते इति नवचत्वारिगुंशते स्वाहैकात् एकान्न न षष्ट्यै षष्ट्यै स्वाहा स्वाहा नवषष्ट्यै नवषष्ट्यै स्वाहा नवषष्ट्या इति नवषष्ट्यै स्वाहैकात् एकान्न नाशीत्यै अशीत्यै स्वाहा स्वाहा नवाशीत्यै नवाशीत्यै स्वाहा नवाशीत्या इति नवाशीत्यै स्वाहैकात् एकान्न न शताय शताय स्वाहा स्वाहा शताय शताय स्वाहा स्वाहा द्वाभ्यां द्वाभ्यागुं शताभ्यां शताभ्याग स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा एकस्मै स्वाहा स्वाहा त्रिभ्यः त्रिभ्यः स्वाहा त्रिभ्यः इति त्रिभ्यः स्वाहा पंचभ्यः पंचभ्यः स्वाहा पंचभ्यः इति पंचभ्यः स्वाहा सप्तभ्यः सप्तभ्यः स्वाहा सप्तभ्यः इति सप्तभ्यः स्वाहा नवभ्यः नवभ्यः स्वाहा नवभ्यः इति नवभ्यः स्वाहैकादशभ्यः एकादशभ्यः स्वाहा एकादशभ्यः इत्येकादशभ्यः स्वाहा त्रयोदशभ्यः त्रयोदशभ्यः स्वाहा त्रयोदशभ्यः इति त्रयोदशभ्यः स्वाहा पंचदशभ्यः
पञ्चदशभ्यः स्वाहा पञ्चदशभ्यगिति पञ्चदशभ्यः स्वाहा सप्तदशभ्यः सप्तदशभ्यः स्वाहा सप्तदशभ्यगिति सप्तदशभ्यः स्वाहैकात् एकान्न न विगुंशत्यै विगुंशत्यै स्वाहा स्वाहा नवविगुंशत्यै नवविगुंशत्यै स्वाहा नवविगुंशत्या इति नवविगुंशत्यै स्वाहैकात् एकान्न चत्वारिगुंशते चत्वारिगुंशते स्वाहा स्वाहा नवचत्वारिगुंशते नवचत्वारिगुंशते स्वाहा नवचत्वारिगुंशत इति नवचत्वारिगुंशते स्वाहैकात् एकान्न न षष्ट्यै षष्ट्यै स्वाहा स्वाहा नवषष्ट्यै नवषष्ट्यै स्वाहा नवषष्ट्या इति नवषष्ट्यै स्वाहैकात् एकान्न नाशीत्यै अशीत्यै स्वाहा स्वाहा नवाशीत्यै नवाशीत्यै स्वाहा नवाशीत्या इति नवाशीत्यै स्वाहैकात् एकान्न न शताय शताय स्वाहा स्वाहा शताय शताय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा द्वाभ्याग स्वाहा स्वाहा चतुर्भ्यः चतुर्भ्यः स्वाहा चतुर्भ्यगिति चतुर्भ्यः स्वाहा षड्भ्यः षड्भ्यः स्वाहा षड्भ्यगिति षड्भ्यः स्वाहा अष्टाभ्यः अष्टाभ्यः स्वाहा स्वाहा दशभ्यः दशभ्यः स्वाहा दशभ्यगिति दशभ्यः स्वाहा द्वादशभ्यः द्वादशभ्यः स्वाहा द्वादशभ्यगिति द्वादशभ्यः स्वाहा चतुर्दशभ्यः चतुर्दशभ्यः स्वाहा चतुर्दशभ्यगिति चतुर्दशभ्यः स्वाहा षोडशभ्यः षोडशभ्यः स्वाहा षोडशभ्यगिति षोडशभ्यः स्वाहा अष्टादशभ्यः अष्टादशभ्यः स्वाहा अष्टादशभ्यगित्यष्टादशभ्यः स्वाहा विगुंशत्यै विगुंशत्यै स्वाहा स्वाहा अष्टानवत्यै अष्टानवत्यै स्वाहा अष्टानवत्या इत्यष्टानवत्यै स्वाहा शताय शताय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा त्रिभ्यः स्वाहा त्रिभ्येति त्रिभ्यः स्वाहा पञ्चभ्यः पञ्चभ्यः स्वाहा पञ्चभ्यगिति पञ्चभ्यः स्वाहा सप्तभ्यः सप्तभ्यः स्वाहा सप्तभ्यगिति सप्तभ्यः स्वाहा नवभ्यः नवभ्यः स्वाहा नवभ्यगिति नवभ्यः स्वाहैकादशभ्यः एकादशभ्यः स्वाहा एकादशभ्यगित्येकादशभ्यः स्वाहा त्रयोदशभ्यः त्रयोदशभ्यः स्वाहा त्रयोदशभ्यगिति त्रयोदशभ्यः स्वाहा पञ्चदशभ्यः पञ्चदशभ्यः स्वाहा पञ्चदशभ्यगिति पञ्चदशभ्यः स्वाहा सप्तदशभ्यः सप्तदशभ्यः स्वाहा सप्तदशभ्यगिति सप्तदशभ्यः स्वाहैकात् एकान्न न विगुंशत्यै विगुंशत्यै स्वाहा स्वाहा नवविगुंशत्यै नवविगुंशत्यै स्वाहा नवविगुंशत्या इति नवविगुंशत्यै स्वाहैकात् एकान्न न चत्वारिगुंशते चत्वारिगुंशते स्वाहा स्वाहा नवचत्वारिगुंशते नवचत्वारिगुंशते स्वाहा नवचत्वारिगुंशते इति नवचत्वारिगुंशते स्वाहैकात् एकान्न न षष्ट्यै
षष्ट्यै स्वाहा स्वाहा नवषष्ट्यै नवषष्ट्यै स्वाहा नवषष्ट्या इति नवषष्ट्यै स्वाहैकात् एकान्न नाशीत्यै अशीत्यै स्वाहा स्वाहा नवाशीत्यै नवाशीत्यै स्वाहा नवाशीत्या इति नवाशीत्यै स्वाहैकात् एकान्न न शताय शताय स्वाहा स्वाहा शताय शताय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा चतुर्भ्यः स्वाहा चतुर्भ्यः चतुर्भ्यः स्वाहाष्टाभ्यः अष्टाभ्यः स्वाहा स्वाहा द्वादशभ्यः द्वादशभ्यः स्वाहा द्वादशभ्यः द्वादशभ्यः स्वाहा षोडशभ्यः षोडशभ्यः स्वाहा षोडशभ्यः षोडशभ्यः स्वाहा विंशत्यै विंशत्यै स्वाहा स्वाहा षण्णवत्यै षण्णवत्यै स्वाहा षण्णवत्या इति षण्णवत्यै स्वाहा शताय शताय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा पञ्चभ्यः स्वाहा पञ्चभ्यः पञ्चभ्यः स्वाहा दशभ्यः दशभ्यः स्वाहा दशभ्यः दशभ्यः स्वाहा पञ्चदशभ्यः पञ्चदशभ्यः स्वाहा पञ्चदशभ्यः पञ्चदशभ्यः स्वाहा विंशत्यै विंशत्यै स्वाहा स्वाहा पञ्चनवत्यै पञ्चनवत्यै स्वाहा पञ्चनवत्या इति पञ्चनवत्यै स्वाहा शताय शताय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा दशभ्यः स्वाहा दशभ्यः दशभ्यः स्वाहा विंशत्यै विंशत्यै स्वाहा स्वाहा त्रिगुंशते त्रिगुंशते स्वाहा स्वाहा चत्वारिगुंशते चत्वारिगुंशते स्वाहा स्वाहा पञ्चाशते पञ्चाशते स्वाहा स्वाहा षष्ट्यै षष्ट्यै स्वाहा स्वाहा सप्तत्यै सप्तत्यै स्वाहा स्वाहा अशीत्यै अशीत्यै स्वाहा स्वाहा नवत्यै नवत्यै स्वाहा स्वाहा शताय शताय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा विंशत्यै स्वाहा स्वाहा चत्वारिगुंशते चत्वारिगुंशते स्वाहा स्वाहा षष्ट्यै षष्ट्यै स्वाहा स्वाहा अशीत्यै अशीत्यै स्वाहा स्वाहा शताय शताय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा पञ्चाशते स्वाहा स्वाहा शताय शताय स्वाहा स्वाहा द्वाभ्यां शताभ्यां शताभ्यां स्वाहा स्वाहा त्रिभ्यः त्रिभ्यः शतेभ्यः त्रिभ्यः त्रिभ्यः शतेभ्यः स्वाहा स्वाहा चतुर्भ्यः चतुर्भ्यः शतेभ्यः चतुर्भ्यः चतुर्भ्यः शतेभ्यः स्वाहा स्वाहा पञ्चभ्यः पञ्चभ्यः शतेभ्यः पञ्चभ्यः पञ्चभ्यः शतेभ्यः स्वाहा स्वाहा षड्भ्यः षड्भ्यः शतेभ्यः षड्भ्यः षडेभ्यः शतेभ्यः स्वाहा स्वाहा सप्तभ्यः सप्तभ्यः शतेभ्यः सप्तभ्यः सप्तभ्यः शतेभ्यः स्वाहा स्वाहा अष्टाभ्यः अष्टाभ्यः शतेभ्यः शतेभ्यः स्वाहा स्वाहा नवभ्यः नवभ्यः शतेभ्यः नवभ्यः नवभ्यः शतेभ्यः स्वाहा
स्वाहा सहस्राय सहस्राय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा शताय स्वाहा स्वाहा सहस्राय सहस्राय स्वाहा स्वाहा युताय अयुताय स्वाहा स्वाहा नियुताय नियुताय स्वाहा नियुतायेति नियुताय स्वाहा प्रयुताय प्रयुताय स्वाहा प्रयुतायेति प्रयुताय स्वाहा अर्बुदाय अर्बुदाय स्वाहा स्वाहा न्यर्बुदाय न्यर्बुदाय स्वाहा निर्बुदायेति अर्बुदाय स्वाहा समुद्राय समुद्राय स्वाहा स्वाहा मध्याय मध्याय स्वाहा स्वाहान्ताय अन्ताय स्वाहा स्वाहा परार्धाय परार्धाय स्वाहा परार्धायेति परार्धाय स्वाहोषसे उषसे स्वाहा स्वाहा व्युष्ट्यै व्युष्ट्यै स्वाहा व्युष्ट्या इति विउष्ट्यै स्वाहोदेष्यते उदेष्यते स्वाहा उदेष्यत इत्युदेष्यते स्वाहोद्यते उद्यते स्वाहा उद्यते इत्युदयते स्वाहोदिताय उदिताय स्वाहा उदितायेत्युदिताय स्वाहा स्वर्गाय स्वर्गाय स्वाहा स्वर्गायेति स्वाहागाय स्वाहा लोकाय लोकाय स्वाहा स्वाहा सर्वस्मै सर्वस्मै स्वाहा स्वाहेति स्वाहा प्रजवं वै प्रजवमिति प्रजवम् वा एतेन एतेन यन्ति यन्ति यत् यद्दशमम् दशममहः अहः पापावहीयम् पापावहीयम् वै पापावहीयमिति पापावहीयम् वा एतेन एतेन भवन्ति भवन्ति यत् यद्दशमम् दशममहः अहर्यः यो वै वै प्रजवम् प्रजवं यथा प्रजवमिति प्रजवम् यथामपचेन अपचेन प्रतिपद्यते प्रतिपद्यते यः प्रतिपद्यत इति प्रतिपद्यते यस्थानुम् स्थानुगुं हन्ति हन्ति यः यो भ्रेषम् भ्रेषण्येति न्येति सः न्येतीति नीयेति स हीयते हीयते सः स यः यो वै वै दशमे दशमे हन् अहन्नविवाक्ये अविवाक्य उपहन्यते अविवाक्य इत्यविवाक्ये उपहन्यते सः उपहन्यत इत्युपहन्यते स हीयते हीयते तस्मै तस्मै यः य उपहताय उपहताय व्याह उपहतायेत्युपहताय व्याहतम् व्याहेति वि आह तमेव एवान्वारभ्य अन्वारभ्य सहम् अन्वारभ्येत्यनु आरभ्य समश्नुते अश्नुतेऽथ अथ यः यो व्याह व्याह सः व्याहेति वि आह स हीयते हीयते तस्मात् तस्मात् दशमे दशमे हन् अहन्नविवाक्ये अविवाक्य उपहताय अविवाक्य इत्यविवाक्ये उपहताय न उपहतायेत्युपहताय न व्युच्यम् व्युच्यमथो युच्यमिति वि उच्यम् अथो खलु अथो इत्यथो खल्वाहुः आहुर्यज्ञस्य यज्ञस्य वै वै समृद्धेन
समृद्धेन देवाः समृद्धेनेति समृद्धेन देवाः सुवर्गम् सुवर्गं लोकम् सुवर्गमिति सुभागम् लोकमायन् आयन यज्ञस्य विरुद्धेन विरुद्धेनासुरान् विरुद्धेनेति विरुद्धेन असुरान् पराभावयन् अभावयन्निति इति यत् खलु खलु वै यज्ञस्य समृद्धं तत् समृद्धमिति समृद्धम् तद्यजमानस्य यद्विरुद्धं विरुद्धं तत् विरुद्धमिति विरुद्धम् तद्भ्रातृव्यस्य सः सायाः यो वै दशमे अभिवाक्य उपहन्यते अभिवाक्य इत्यभिवाक्ये उपहन्यते सः उपहन्यत इत्युपहन्यते स एवाति अतिरेचयति ते ये बाह्यादृशीकवः स्युस्ते ते ब्रूयुर्यदि तत्र न विन्देयुरन्तः सदसाद्युच्यम् अन्तः सदसादित्यन्तः सदसात् व्युच्यं युच्यमिति विउच्यम् यदि तत्र न विन्देयुर्गृहपतिना व्युच्यम् गृहपतिनेति गृहपतिना व्युच्यम् तत् व्युच्यमिति विउच्यम् तद्व्युच्यम् युच्यमेव व्युच्यमिति विउच्यम् एवाथ अथ वै वा एतत् सर्पराज्ञया ऋग्भिः सर्पराज्ञया इति सर्पराज्ञयाः ऋग्भिः स्तुवन्ति ऋग्भिरित्यृग्भिः स्तुवन्ति इयं वै सर्पतः सर्पतो राज्ञी यद्वै वा अस्याम् किञ्च अर्चन्ति यदाडृचुः आडृचुस्तेन तेनेयम् इयगुं सर्पराज्ञी ते सर्पराज्ञीति सर्पराज्ञी ते यदेव किञ्च स वाचाडृचुः आडृचुर्यत् यदतोऽध्यर्चितारः अर्चितारस्तत् उभयमाप्त्वा अवरुध्येत्यवरुध्य तिष्ठामेति इति ताभिर्मनसा स्तुवते न वै वा इमामश्वरथः अश्वरथो न अश्वरथ इत्यश्वरथः नाश्वतरीरथः अश्वतरीरथः सद्यः अश्वतरीरथ इत्यश्वतरीरथः सद्यः पर्याप्तुमर्हति पर्याप्तुमिति पर्याप्तुम् अर्हति मनो वै वा इमागुं सद्यः पर्याप्तुमर्हति
पर्याप्तुमिति पर्याप्तुम् अर्हति मनः मनः परिभवितुम् परिभवितुमथ परिभवितुमिति परिभवितुम् अथ ब्रह्म ब्रह्म वदन्ति वदन्ति परिमिताः परिमिता वै परिमिता इति परिमिताः ऋचः ऋचः परिमितानि परिमितानि सामानि परिमितानीति परिमितानि सामानि परिमितानि परिमितानि यजोगुंषि परिमितानीति परिमितानि यजोगुष्यथ अथैतस्य एतस्यैव एवान्तः अन्तो नास्ति नास्ति अस्ति यत् यद्ब्रह्म ब्रह्म तत् तत्प्रतिगृह्णते प्रतिगृह्णत प्रतिगृह्णत इति प्रतिगृह्णते आचक्षीत चक्षीत सः सप्रतिगरः प्रतिगर इति प्रतिगरः ब्रह्मवादिनो वदन्ति ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति किं द्वादशाहस्य द्वादशाहस्य प्रथमेन द्वादशाहस्येति द्वादशाहस्य प्रथमेनाह्नद्विजाः ऋत्विजां यजमानः यजमानो वृङ्क्ते वृङ्क्त इति तेजः तेज इन्द्रियम् इन्द्रियमिति इति किं द्वितीयेन द्वितीयेनेति इति प्राणान् प्राणानन्नाद्यम् प्राणानिति प्राणान् अन्नाद्यमिति अन्नाद्यमित्यन्न अद्यम् इति किं तृतीयेन तृतीयेनेति इति त्रीनिमान् इमान् लोकान् लोकानिति इति किं चतुर्थेन चतुर्थेनेति इति चतुष्पदः चतुष्पदः पशून् चतुष्पद इति चतुःपदः पशूनिति इति किं पञ्चमेन पञ्चमेनेति इति पञ्चाक्षरां पङ्क्तिम् पञ्चाक्षरामिति पञ्च अक्षरां पङ्क्तिमिति इति किं षष्ठेन षष्ठेनेति इति षड् ऋतूनिति इति किं सप्तमेन सप्तमेनेति इति सप्तपदागुं षट्वरीं सप्तपदामिति सप्तपदां षट्वरीमिति इति किमष्टमेन अष्टमेनेति अष्टाक्षरां गायत्रीम् अष्टाक्षरामित्यष्टाक्षरां गायत्रीमिति इति किं नवमेनेति इति त्रिवृतज्ञस्तोमम् त्रिवृतमिति त्रिवृतम् स्तोममिति इति किं दशमेनेति इति दशाक्षरां विराजम् दशाक्षरामिति दश अक्षरां विराजमिति विराजम् इति किमेकादशेन एकादशेनेति एकादशाक्षरान् दृष्टुभम् एकादशाक्षरामित्येकादश अक्षरां दृष्टुभमिति इति किं द्वादशेनेति इति द्वादशाक्षरान् जगतीम् द्वादशाक्षरामिति द्वादश अक्षरां जगतीमिति इत्येतावत् एतावद्वै वा अस्ति यावदेतत्
एतद्यावत् यावदेव एवास्ति अस्ति तत् तदेषाम् येषाम् वृङ्क्ते वृन्द इति वृन्ते एष वै वा आप्तः आप्तो द्वादशाः द्वादशाहो यत् द्वादशाः इति द्वादशाः यत्रयोदश रात्रः त्रयोदश रात्रः समानम् त्रयोदश रात्र इति त्रयोदश रात्रः समानगुंहि ह्येतत् एतदः हर्यत् यत्प्रायणीयः प्रायणीयश्च प्रायणीय इति प्रायणीयः चोदयनीयः उदयनीयश्च उदयनीय इत्युत अयनीयः त्र्यतिरात्रः त्र्यतिरात्रो भवति त्र्यतिरात्र इति त्रि अधिरात्रः भवति त्रयः त्रय इमे लोकाः लोका येषाम् लोकानाम् लोकानामाप्त्यैः आप्त्यैः प्राणः प्राणो वै प्राण इति प्राणः वै प्रथमः प्रथमोऽधिरात्रः अधिरात्रो व्यानः अधिरात्र इत्यधिरात्रः व्यानो द्वितीयः व्यान इति व्यानः द्वितीयोपानः अपानस्तृतीयः अपान इत्यपानः तृतीयः प्राणापानो दानेषु प्राणापानो दानेष्वेव प्राणापानो दानेष्वि प्राणापान उदानेषु एवान्नाद्ये अन्नाद्ये प्रति अन्नाद्य इत्यन्नाद्येः प्रतितिष्ठन्ति तिष्ठन्ति सर्वम् सर्वमायुः आयुर्यन्ति यन्ति ये य एवम् विद्वागुंसः विद्वागुंसस्त्रयोदशरात्रम् त्रयोदशरात्रमासते त्रयोदशरात्रमिति त्रयोदशरात्रम् आसते तत् तदाहुः आहुर्वाग् वाग्वै वागेषा एषा वितता विततायत् विततेति तथा हरिः ॐ श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।